श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं शततमः सर्गः। तस्मिन् प्रतिहते स्त्रेतु रावणो राक्षसाधिपः, क्रोधं च द्विगुणं चक्रे क्रोधाच्छास्त्रमनन्तरं, मयेन विहितं रौद्रम् अन्यदस्त्रं महाद्युतिः, उत्स्रष्टुं रावणो भीमं राघवाय प्रचक्रमे, ततः शूलानि निश्चेरुर्गताश्च मुसलानि च, कार्मुका दीप्यमानानि वज्रसाराणि सर्वशः, मुद्गरः कूटपाशाश्च दीप्ताशासनयस्यथा, निष्पेतुर्विविधास्तीक्ष्णा वाता इव युगक्षये, तदस्त्रं राघव श्रीमान् उत्तमास्त्रविदाम्बरः, जगान परमास्त्रेण गन्धर्वेण महाद्युतिः, तस्मिन् प्रतिहते स्त्रे तु राघवेन महात्मना, रावणक्रोधतां राक्षः सौरमस्त्रमुदीरयत्, ततः चक्राणि निष्पेतुर्भास्वराणि महान्ति च, कार्मुकात् भीमर्वेगस्य दशग्रीवस्य धीमतः, तैरासीद् गगनं दीप्तं सम्पतद्भिः समन्ततः, पतद्भिश्च दिशो दीप्तैः चन्द्रसूर्यैर् ग्रहैरिव, तानि चित्तेदबाणौघैः चक्राणि तु स राघव, आयुधानि च विचित्राणि रावणस्य चमूमुखे, तदस्त्रं तु हतं दृष्ट्वा रावणो राक्षसाधिपः, विव्याधदशभिर्बाणै रामं सर्वेषु मर्मसु, सविद्धो दशभिर्वबाणैर्महाकामुकानि श्रुतैः, रावणेन महातेज न प्राकम्पत राघवः, ततो विव्याध गात्रेषु सर्वेषु समितिञ्जयः, राघवस्तु सुसंक्रुद्धो रावणं बहुभिशरैः, एतस्मिन्नन्तरे क्रुद्धो राघवस्यानुजो बलि, लक्ष्मणसायकां शब्द जग्राह परवीरः, तैः सायकैः महावेगै रावणस्य महाद्युतिः, ध्वजं मनुष्यजीशं तु यतस्य विच्छिच्छेदनैकता, सारथेश्चापि बाणेन शिरोज्वलितकुण्डलं, जगार लक्ष्मण श्रीमान् नैरुत्तस्य महाबलः, तस्य बाणैश्च चिच्छेद धनुर्गजकरोपमम्, लक्ष्मणो राक्षसेन्द्रस्य पञ्चभिर्निशितैस्तदा, नीलमेघनिबांशास्य सदश्वान् पर्वतोपमान्, जगानाप्लुत्य गदया रावणस्य विभीषणः, हताश्चातुस्तदा वेगद् अप्लुत्य वेगतवप्लुत्य महारथान्, कोपपाहारयत् तीव्रं भ्रातरं प्रति रावणः, ततः शक्तिं महाशक्तिः प्रदीप्तामशनीमिव विभीषणाय चिक्षेप राक्षसेन्द्रः प्रतापवान्, अप्राप्तामेव तां बाणैः स्त्रिभिश्चिच्छेद लक्ष्मणः, अतो दतिष्ठत् सन्नादो वानराणां महारणे, सपपादत्रिधा छिन्न शक्तिकाञ्चन मालिनी, सविस्फुलिङ्ग ज्वलिता महोल्विकेन दिवश्च्युता, ततः सम्भाविततरां कालेनापि दुरासदां, जग्राह विपुलां शक्तिं दीप्यमानं स्वतेजसा, सा वेगेता बलवता रावणेन दुरात्मना, जज्ज्वालसु महातेज दीप्ताशनि समप्रभा, एतस्मिन्नन्तरे वीरो लक्ष्मणस्थं विभीषणं प्राणसंशयमापन्नं तूर्णमभ्यव अवब
तूर्णमभ्यवपद्यत तं विमोक्षयितुं वीरशापमायस्य लक्ष्मणः रावणं शक्तिहस्तं वै शरवर्षैरवाकिरत् कीर्यमानशरैगेण शरौगेण विसृष्टेन महात्मना सप्रहर्तुं मनश्चक्रे विमुखीकृतविक्रमः मोक्षितं भ्रातरं दृष्ट्वा लक्ष्मणेन स रावणः लक्ष्मणाभिमुखस्तिष्ठन् निदं वचनमब्रवीत् मोक्षितस्ते बलश्लाघीनं यस्मान्नेत् यस्मादेवं विभीषणः विमुच्य राक्षसं शक्तिस्त्वदीयं त्वयीयं विनिपात्यते एषा ते हृदयं भित्त्वा शक्तिर्लोहित लक्ष्मण लक्षणा मद्बाहुपरिगोत्सृष्टा प्राणानादाय यास्यति इत्येवमुक्त्वा तां शक्तिम् अष्टघण्टां महास्नवान् महास्वनां मयैव मायाविहितमा हितामममोघां शत्रुघातिनीं लक्ष्मणाय समुद्दिश्य ज्वलन्तीमिव तेजसा रावणः परमक्रुद्धश्चिक्षपे च ननाद च साक्षिप्ता भीमम वेगेन वज्राशनिसमस्वना शक्तिरभ्यपतद्वेगाल् लक्ष्मणं रणमूर्धनि तामनुव्याहरत् शक्ति मा पतन्तीं स राघवः स्वस्त्यस्तु लक्ष्मणायेति मूगा भव हयोद्यमा रावणेन रणे शक्तिः क्रुद्धेनाशि विषेपमा मुक्ता शूरस्य भीतस्य लक्ष्मणस्य ममञ्जसा न्यपतत् स महावेगा लक्ष्मणस्य महोरसि जिह्वेवोरगराजस्य दीप्यमाना महाद्युतिः ततो रावणवेगेन सुदूरमवगाढया शक्त्या विभिन्नहृदयः पपात भुवि लक्ष्मणः तदवस्थं समीपस्थो लक्ष्मणं प्रेक्ष्य राघवः भ्रातृस्नेहान्मा तेज विषण्णहृदयोऽभवत् समुहूर्तमिव ध्यात्वा बाष्पपर्याकुलेक्षणः बभूव संरम्धरतरो युगान्त इव पावकः न विषादस्य कालोऽयम् इति सञ्चिन्त्य राघवः चक्रे सुतुमुलं युद्धं रावणस्य वधे धृतः सर्वयत्नेन महता लक्ष्मणं परिवीक्ष्य च सददर्श ततो रामः शक्त्या भिन्नं महाहवे लक्ष्मणं रुधिरादिग्धं सपन्नगमिवाचलम् तामपि प्रहितां शक्तिं रावणेन बलीयसा यत्नतस्ते हरिश्रेष्ठ नशेकुरव अभमर्दितुम् अर्दिताश्चैव बाणौघैस्ते प्रवेकेण रक्षसां सौमित्री सा विनिर्भिद्य प्रविष्टा धरणीतलम् तां कराभ्यां परामृश्य रामशक्तिं भयावहां बभञ्ज समरे क्रुद्धो बलवान् विचकर्ष च तस्य निष्कर्षत शक्तिं रावणेन बलीयसा क्षरा सर्वेषु गात्रेषु पतिता मर्ममो भेदिनः अचिन्तयित्वा तान् बाणान् समाश्लिष्य च लक्ष्मणम् अब्रवीत् च हनूमन्तं सुग्रीवं च महाकपिं लक्ष्मणं परिवार्यैवं तिष्ठध्वं वानरोत्तमा पराक्रमस्य कालोऽयं सम्प्राप्तो मे चिरेत्सितः पापात्मायं दशग्रीवो वध्यतां पापनिश्चयः
काङ्क्षितं चापकस्येव धर्मान्ते गर्मान्ते मेघदर्शनम्। अस्मिन् मुहूर्ते ते निश्चिरात् सत्यं प्रति शृणोमि वः। अरावणम रामं वा जगद्रक्ष्यत वानराः। राज्यनाशं वने वासं दण्डके परिधावनम्। वैदेह्याश्च परामर्शो रक्षोभिश्च समागमम्। प्राप्तं दुःखं मद्घोरं क्लेशश्च निरयोपमा। अद्य सर्वमहं त्यक्ष्ये निहत्वा रावणं रणे। यदर्थं वानरं सैन्यं समानीतमिदं मया। सुग्रीवश्च कृतो राज्ये निहत्वा वालिनं रणे। यदर्थं सागरः कान्तः हे सेतुर्बन्धश्च सागरे। सोऽयमद्य रणे पापश्चक्षुर्विषयमागतः। चक्षुर्विषयमागत्य नायं जीवितुमर्हति। दृष्टिं दृष्टिविषय विषस्येव सर्पस्य गमरावणः। यथा वा वैनते यस्य दृष्टिं प्राप्तो भुजङ्गमः। सुखं पश्यत दुर्दशां युद्धं वानरपुङ्गवाः। आसीनाः पर्वताग्रेषु ममेदं रावणस्य च। अद्य पश्यन्तु रामस्य रामत्वं मम संयुगे। त्रयो लोका स गन्धर्वा सिद्धगन्धर्वचारणाः। अद्य कर्म करिष्यामि यल्लोका सनराचराः सन्नराचराः। सदेव कथयिष्यन्ति यावद् भूमिर्धरिष्यति। समागम्य सदा लोके यथा युद्धं प्रवर्तितम्। एवमुक्त्वा शतैर्बाणैस्तप्तकाञ्चनभूषणैः आजघानरणे रामो दशग्रीवं समाहितः। प्रविदैर्मुसलैश्चापि रावणः। अभ्यवर्षस्तदा रामं धाराभिरिवतो यदः। राम रावणमुक्तानाम् अन्योन्यभि निघ्नतां। वराणां च शराणां च बभूवतु मुलः सवनः। विच्छिन्नाश्च विकीर्णाश्च राम रावणयोः शराः। अन्तरिक्षात् प्रदीप्ताग्रा निपेतुर्धरणीतले। तयोर्जातलन निर्घोषो राम रावणयोर्महान्। त्रासनः सर्वभूतानां बभूवाद्भुतदर्शनः। विकीर्यमान शरजालवृष्टिर्महात्मनां दीप्तधनुष्मत्मतः। भयात् प्रदुद्राव समेत्य रावणो यथा निलेनाभिहतो बलाहकः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे शततमः सर्गः।